अभिवादये अहमस्मि गवीषद् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। पाकिस्तानद्वारा प्रक्षेपास्त्रैः अथ ड्रोन यन्त्रैः भारते कृताः आक्रमणप्रयासाः विफलतां गताः। पाकिस्तानदेशस्य कार्याचरणस्य समुचितः कृतः प्रतीकारः। सीमावर्तिषु राज्येषु सावधानानि सुरक्षाबलानि। जम्मू, श्रीनगर, चंडीगढ़, अमृतसर, जैसलमेर इत्येतानि समेत्य आहत्य 24 विमानपत्तनानि पिनद्धानि। पंजाब, चंडीगढ़, जम्मू कश्मीर स्थिताः विद्यालयाः अपि स्युः पिहिताः। गृहमन्त्री अमित शाहः सीमा सुरक्षाबलस्य अथ केन्द्रीयौद्योगिकसुरक्षाबलस्य महानिदेशकाभ्यां सुरक्षां सुनिश्चेतुं निर्दिष्टवान्। संयुक्त राज्य अमेरिका यूरोपवर्ती संघटनम् अथ इटली देशं समेत्य विविध देशैः सह संपर्के विदेशमन्त्री। असौ उक्तवान् पाकिस्तानपरतया यदि संघर्षः अभिवृद्धः तर्हि कठोरां प्रतिक्रियां सम्मुखीकुर्यात् पाकिस्तानदेशः। प्रशासनेन परामृष्टं यत् भारतं विरुध्य पाकिस्तानद्वारा प्रसार्यमाणाः मिथ्यावार्ताः मिथ्याचलचित्राणि नैव विश्वासयोग्यानि। पठानकोट अथ राजौरी इत्यत्र आतंकवादिनाम् आत्मघात्याक्रमणपरा वार्ता अपि अस्ति सर्वथा मिथ्या। रॉबर्ट प्रीवोस्ट इत्येषः कैथोलिक चर्च परम्परायाः इतिहासे पोप पदासीनः प्रथमः संयुक्तराज्यामेरिकादेशीयः संवृत्तः। 14 क्रमिकः पोप लियो इति नाम्ना अभिज्ञातः भवेत्। प्रीवोस्ट इत्यसौ अथ वार्ताः विस्तरेण। भारतेन जम्मू क्षेत्रमालक्ष्य पाकिस्तानस्य षड्यन्त्रपरम् आक्रमणं विफलं कृतम्। तावत् पाकिस्तानेन जम्मू क्षेत्रमालक्ष्य प्रक्षेपकास्त्रेण अथ ड्रोन यन्त्रैः आक्रमणप्रयासः कृतः आसीत्। एतस्मिन् क्रमे पाकिस्तानपक्षतः 8 प्रक्षेपकास्त्राणां प्रयोगपुरस्सरं सतवारी, सांबा, आरएसपुरा, अरनिया क्षेत्रेषु आक्रमणं सञ्जातं। परं पाकिस्तानदेशस्य प्रक्षेपकास्त्राणि, ड्रोन यन्त्रक्रमाणि च एयर डिफेन्स सिस्टम इत्यनेन रक्षोपकरणेन विफलीकृतानि। तत्रैव गुजरातराज्यस्य भुजस्थले, राजस्थानराज्यस्य बीकानेर क्षेत्रे, श्रीगंगानगर, जैसलमेर, जोधपुरेषु संभाव्यमानैः प्रक्षेपास्त्रैः आक्रमणं निध्याय ब्लैकआउट इति सुरक्षोपायः घोषितं गतः। तावत् हिमाचलप्रदेशस्य धर्मशाला प्राङ्गणे आयोज्यमाने IPL इत्येतस्मिन् क्रीडावधौ अपि ब्लैकआउट इति सुरक्षोपायः घोषितः। क्रीडाप्राङ्गणात् दर्शकाः सर्वे सुरक्षितं बहिः प्रेषिताः। तत्रैव गुजरातराज्यस्य भुजस्थले, राजस्थानराज्यस्य बीकानेर क्षेत्रे, श्रीगंगानगर, जैसलमेर, जोधपुरेषु संभाव्यमानैः प्रक्षेपास्त्रैः आक्रमणं निध्याय ब्लैकआउट इति सुरक्षोपायः घोषितं गतः। तावत् हिमाचलप्रदेशस्य धर्मशाला प्राङ्गणे आयोज्यमाने IPL इत्येतस्मिन् क्रीडावधौ अपि ब्लैकआउट इति सुरक्षोपायः घोषितः। क्रीडाप्राङ्गणात् दर्शकाः सुरक्षितं बहिः प्रेषिताः आसन्। जालंधर नगरतः ड्रोन यन्त्रेण कृतस्य आक्रमणस्य किञ्चन चलचित्रं जनसञ्चारमाध्यमेषु बहुधा प्रसार्यमाणमस्ति। यद्यपि प्रसार्यमाणं तत् चलचित्रं क्षेत्रवर्तिनः दाहस्य अस्ति। चलचित्रस्य एतस्य समयः सायं 9:30 अस्ति। परं प्रथमं ड्रोन यन्त्राक्रमणं रात्रौ प्रायः 9 वादने दृष्टिं गतम्। जालंधर जनपदाधिकारी तावत् एतादृशानि चलचित्राणि कुत्रापि न प्रेषयितुम् अग्रे सारयितुं वा परामृष्टवान् अस्ति। भारत-पाकिस्तान सीमयोः प्रवर्तमाने संघर्षमध्ये देशस्य सुरक्षादृशा भारतेन पश्चिममध्यक्षेत्रेषु प्रायः 24 विमानपत्तनस्थलानि अस्थायीरूपेण पिनद्धानि।
सहैव विमानपत्तनस्थलेषु सुरक्षोपायसंवर्धनाय अपि आदेशः प्रदत्तः। एयर इंडिया इत्येतस्य विमानस्य यात्रिभ्यः यात्रापरामर्शाः अपि प्रदत्ताः सन्ति। तावत् भारतीय विमानपत्तन प्राधिकरणेन प्रकाशितं यत् संवेदनशीलक्षेत्रेषु नागरिक विमानसञ्चालने प्रभाविरूपेण प्रतिबन्धः प्रवर्तितः अस्ति। एतानि प्रभावितानि विमानपत्तनस्थलानि सन्ति श्रीनगर, जम्मू, लेह, चंडीगढ़, अमृतसर, लुधियाना, पटियाला, बठिंडा, हलवारा, पठानकोट, भुंतर, शिमला, गग्गल, धर्मशाला, किशनगढ़, जैसलमेर, जोधपुर, बीकानेर, मुंद्रा, जामनगर, राजकोट, पोरबंदर, कांडला, केशोद, भुज, ग्वालियर, हिंडन इत्येतानि। एतन्मध्ये केन्द्रीय गृहमन्त्री अमित शाहः सीमसुरक्षाबलस्य महानिदेशकेन समं संवादं समाचर्य सीमस्थितिं समीक्षितवान्। योगपदेव गृहमन्त्री विमानपत्तनसुरक्षा सम्बन्धे केन्द्रीयोद्योगिकसुरक्षाबलस्य महानिदेशकेन समम् अपि वार्तां कृतवान्। अत्रान्तरे असौ देशस्य प्रमुखेषु विमानपत्तनस्थलेषु अतिरिक्तसुरक्षाव्यवस्थां कर्तुं निर्दिष्टवान्। गृहमन्त्रिणा सकलानि सुरक्षाभिकरणानि समन्वितरणनीत्यनुगुणं कार्याचरणाय निर्दिष्टानि, येन आतङ्किगतिविधीनां प्रयासः यथासमयं निष्फलः भवेत् इति। विदेश मंत्री डॉक्टर एस जयशंकरः संयुक्त राज्य अमेरिकीयेन विदेशमन्त्रिणा मार्को रूबियो इत्यनेन समं संवादं कृत्वा आतङ्कवादं प्रति भारतस्य लक्षितसन्तुलितप्रतिक्रियां च रेखाङ्कितवान्। विदेशमन्त्री कथितवान् यत् आतङ्कवादस्य प्रसारपरकाय कथमपि प्रसाराय यथावश्यकं प्रत्युत्तरं प्रदास्यते। तावत् विदेशमन्त्री यूरोपीयायोगस्य उपाध्यक्षेण इटली देशस्य उपप्रधानमन्त्रिणा अथ विदेशमन्त्रिणा एंटोनियो तंजानी इत्यनेन समम् अपि वार्तां कृतवान्। विदेशमन्त्रिणा स्पष्टं प्रतिपादितं यत् भारतेन संयमपूर्वकं निजकार्यं सम्पादितम्। अत्रान्तरे कथमपि संघर्षस्थितिः भवति चेत् कठोरप्रत्युत्तरं प्रदास्यते इति। विदेशमन्त्री डॉक्टर एस जयशंकरः ईरान देशस्य विदेशमन्त्रिणा सैयद अब्बास अराघची इत्यनेन सह द्विपक्षीयां वार्तां कृतवान्। डॉक्टर एस जयशंकरः ईरान देशस्य विदेशमन्त्रिणं सिन्दूराभियानस्य विषये ख्यापितवान् अथ प्रतिपादितवान् यत् भारतीयसैन्यबलेन केवलम् आतङ्किकेन्द्राणि लक्ष्यीकृत्य एव आक्रमणं कृतम्। विदेशमन्त्री तत्र स्पष्टं कृतवान् यदि पाकिस्तानदेशः आक्रमणं कुर्यात् तर्हि कठोरमुत्तरम् असौ सम्मुखीकुर्यात् इति। You are visiting India at a time when we are responding to a particularly barbaric terrorist attack on 22nd April in the Indian Union territory of Jammu and Kashmir. This attack compelled us to respond on 7th May by striking at cross-border terrorist infrastructure. Our response was targeted and measured. It is not our intention to escalate the situation. However, if there are military attacks on us, there should be no doubt that it will be met with a very, very firm response. As a neighbor and a close partner, it is important that you have a good understanding of the situation. भारत पाकिस्तान संघर्ष मध्ये प्रशासनेन जनाः परामृष्टाः यत् पाकिस्तानद्वारा प्रसार्यमाणाः मिथ्यावार्ताः, मिथ्याचलच्चित्राणि नैव विश्वासयोग्यानि सन्ति। पठानकोट अथ राजौरी इत्यत्र आतङ्कवादिनाम् आत्मघात्याक्रमणपरा या वार्ता समक्षमागता सा अपि सर्वथा मिथ्या अस्ति। अतः एतादृशीषु मिथ्यासूचनासु देशवासिनः विश्वासं नैव कुर्वन्तु इति। संसदीय कार्यमंत्री किरेन रिजिजू इत्येषः ह्यः सर्वदलीयोपवेशनानन्तरं वार्ताहरान् सम्बोधयन् कथितवान् यत् उपवेशने सर्वैः अपि दलैः एकता प्रदर्शिता। अत्रान्तरे तावत् संसदीय कार्यमंत्री जनान् परामृष्टवान् यत् ते कथमपि भ्रामकसूचनासु विश्वासं नैव कुर्वन्तु इति। रक्षा मंत्री ने कहा है कि ये ऑनगोइंग ऑपरेशन है, इसलिए पूरे एक घटना को अलग से ब्रीफिंग या अलग से उसको प्रेजेंटेशन करना सही नहीं है, क्योंकि घटना चल रही है, आप सबको मालूम है।
इसलिए उसको उस तरीके से ब्रीफिंग नहीं होते हैं। इसमें पॉलिटिकल पार्टीज का ब्रॉड कंसेंसस के लिए ये बैठक था, इसलिए वैसे ही बैठक चली और संपन्न हुआ। तावत् ह्यः एव सर्वदलीय उपवेशने सहभागितायाः अनन्तरं कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गे इत्यसौ उक्तवान् यत् एतस्यां संकटस्थितौ देशहितार्थं वयं संघटिताः स्मः। असौ प्रशासनस्य कार्याचरणं प्रशस्तवान् अथ यथायोग्यं कर्तुं विश्वासवचांसि प्रकटितवान्। हम सभी जितने भी पार्टी के लोग थे, सभी ने ये बताया कि इस घड़ी में, इस संकट के घड़ी में हम सब आपके साथ हैं और आप जो काम कर रहे हैं करते रहिए और देश के हित में हम आपके साथ रहेंगे। तत्रैव AIMIM इति दलप्रमुखः असदुद्दीन ओवैसी इत्यसौ सिन्दूराभियानार्थं भारतीयसैन्यबलानि अथ प्रशासनं वर्धापितवान्। असौ उक्तवान् यत् TRF इत्येतत् विरुध्य एकम् अन्ताराष्ट्रियाभियानं प्रवर्तनीयम्। सहैव संयुक्तराज्यामेरिकादेशः अपि एतत् सङ्घटनं वैदेशिकातङ्किसङ्घटनत्वेन उद्घोषयेत् इति। आज के ऑल पार्टी मीटिंग में मैंने कॉम्प्लीमेंट किया हमारी आर्म फोर्सेस को और भारत सरकार को कि उन्होंने एक ऑपरेशन सिंदूर को अंजाम दिया। मैंने अपनी बात में ये कहा कि एक इंटरनेशनल कैंपेन हमको चलाना चाहिए TRF के खिलाफ, और ख़ास तौर से सिक्योरिटी काउंसिल इसको डिजिग्नेट करे और हमको यूनाइटेड स्टेट्स ऑफ अमेरिका को ये बताना है कि वो अपने ही मुल्क में इसको फॉरेन टेररिस्ट ऑर्गेनाइजेशन डिजिग्नेट करे। रॉबर्ट प्रीवोस्ट इत्येषः रोमन कैथोलिक चर्च इत्येतस्यां परम्परायां क्रिस्तीय प्रार्थना सभागृहस्य पोप इत्येतस्मै पदाय चितः। रोमन कैथोलिक चर्च परम्परायां प्रप्रथमं तावत् संयुक्तराज्यामेरिकादेशस्य कोऽपि कार्डिनल पदासीनः पोप इत्येतस्मै पदाय चितः अस्ति। तावत् रॉबर्ट प्रीवोस्ट इत्येषः साम्प्रतं पोप लियो चतुर्दश नाम्ना अभिज्ञास्यते। तत्रैव पोप इत्येतस्मै पदाय चयनानन्तरं लियो चतुर्दश इत्येषः प्रथमं तावत् स्वीयां प्रतिक्रियां प्रकाशितवान् अथ शान्तिसन्धारणाय निवेदितवान्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।